श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मज्जे शिवाकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्ताचिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ककारः पातु शीर्षं मे इकारः पातु पालकम् इकारश्चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवनसन्निकः हकारः पातु कण्ठं मे सकारः स्कन्ददेशकम् ककारो हृदयं पातु हकारो जठरं तथा लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकं कामकूटः सदा पातु कटिदेशं ममावतु सकारः पातु चोरु मे ककारः पातु जानुनी लकारः पातु जङ्गे मे ह्रीङ्कारः पातु गुल्फकौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं निहतः प्रातस्तस्य लोकावशं वदः।